Namaste devotees. Today it is the favorite day of Lord Hanuman. On this day, Lord Hanuman returned victorious after finding Mata Sita and after setting Golden Lanka into fire. So, this day is celebrated as Hanuman Jayanti in some parts of India. So, let's listen to a very powerful Lord Hanuman mantra. This mantra is named as Mantratmaka Shri Maruti Mantra. By listening to this powerful and rare mantra today with devotion for 108 times each in the morning and evening, negative energies will be destroyed instantly, good health will be obtained, and happiness will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Jai Hanuman. बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका
बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका
बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका
बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते
लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु
हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोऽपि त्वमेवाशु हनुमान् राक्षसान्तका